तत्पश्चात अन्य कृते प्रणय दातव्य वासना आगतवती अद्य शिवरस्य द्वितीय दिवस अद्य शिविरस्य द्वितीय दिवस बारं बारं शिविरे पुनरावृत्ति करणीय कारणं न शिविरे पुनरावृत्ति भवति तर्हि अधिकाधिक लाभ अतएव संकल्प गीतं तु आवश्यकं तत्पश्चात शिविर प्रारंभं भवति इति सौभाग्य स्वामी दयानंद स्मृति 10 दिवसात्मक राष्ट्रीय संस्कृत संभाषण शिविरम अस्मिन् शिविरे अहम् न सर्वेषां कृते धन्यवाद ज्ञापयामि भवन्तः आगच्छन्ति शिविरं कारणं संस्कृत वदनं सम्प्रति अति आवश्यकं बहवः सदस्याः सन्ति ये न वदन्ति संस्कृतं अतएव संस्कृत वातावरण निर्माणस्य कृते जनजन जने जने गृहे गृहे संस्कृत भाषायाः प्रचारं भवेत् एतस्य कृते संस्कृत संभाषण शिविरं चलति वयं सर्वे जानीमः अस्य शिविरस्य तु मूल रूपेण इतः पूर्वम् अपि चत्वारि शिविराणि अभवन् अस्मिन् शिविरे अपि सदस्याः सम्यक् अतएव अस्य मुख्य रूपेण दायित्वं संयोजक राष्ट्रीय संयोजक रूपेण अस्ति पिंटू कुमारः यः सर्वदा सहयोगं करोति दिल्लीतः अस्मिन् शिविरे अधिकाधिक संख्या अस्ति पाटलिपुत्रतः अपि अस्ति लखनऊ मध्यतः उत्तर प्रदेशतः अपि संख्या एतेन प्रकारेण संपूर्ण भारतवर्षस्य संस्कृतज्ञः संस्कृतप्रेमिणः अस्मिन् शिविरे सन्ति दयानन्दस्य उपरि तु सम्यक् रूपेण विचारं भवति अभवत् अपि पुनः भविष्यति वयं सर्वे जानीमः समापन समारोहे प्रतियोगिता भवति प्रतियोगिता मध्ये ये प्रथम द्वितीय तृतीय स्थानस्य कृते पुरस्कारः अस्ति नमो नमः रागिनी वर्मा महोदय आगतवती ऐसा अपि राष्ट्रीय संयोजिका अतएव सम्यक् रूपेण शिविरं चलति सर्वे सहयोगं कुर्वन्ति संस्कृत परिवारस्य निर्माणस्य कृते सर्वे जानन्ति अस्य शिविरस्य आयोजकः संस्थाद्वयं बिहार संस्कृत संजीवन समाज एवं सर्वत्र संस्कृतम् अभियान अस्ति आधुनिको भव संस्कृतं वद अभियान द्वारा शिविरं भवति अतएव शिविरं चलति अहम् इच्छामि अस्य शिविरस्य संकल्प गीतम् अद्य प्रस्तुति करिष्यति अहं करोमि महोदय का अहं करोमि वा कर्तुं शक्नोमि महोदय भवान् करोतु कोऽपि चिन्ता न संकल्प गीत द्वारेण शिविर प्रारम्भं समय अभवत् समयानुसारेण प्रारम्भम् अस्तु महोदय अथ संकल्प गीतम् पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा लिखामि संस्कृतं शुद्धं संस्कृत मम जीवनं संस्कृत मम जीवनं संस्कृतं अग्रतः अस्तु संस्कृतं पृष्ठतः अस्तु संस्कृतं सर्वतः अस्तु संस्कृत मध्ये वसामयं संस्कृतं मध्ये वसामयं संस्कृति संस्कृते संस्कृति ही गेया संस्कृते सकला कला संस्कृते सर्वं शास्त्रं संस्कृते किं न विद्यते संस्कृते किं न विद्यते संस्कृतस्य प्रचाराय नैजं सर्वं ददामयं संस्कृतस्य प्रचाराय नैजं सर्वं ददामयं संस्कृतस्य च सदा भक्ति वंदे संस्कृत मातरम वंदे संस्कृत मातरम न अति सुंदरम पिंटू महोदय अस्य कार्यक्रमस्य राष्ट्रीय संयोजकः संकल्प गीतं प्रस्तुति कृतवान् इतः अनन्तरं एकं गीतं स्वागत गीतं
अन्य राष्ट्रीय संयोजिका रागिनी वर्मा महोदया प्रस्तुति करी सती। नमो नमः महोदया सर्वेषां नमो नमः। नमो नमः उग्रनाथ भी आगतवान न इति गर्व से विषय रागिनी वर्मा महोदया न स्वागत गीतम उद्घोटनम करो तू रवम उद्घोटनम। स्वागत मस्ती आगच्छन्तु अस्मिन् शिविरे उपविशन्तु अत्र वदन्तु तत्र वदन्तु गृहे सदा संस्कृतं वदन्तु। स्वागत मस्ती आगच्छन्तु अस्मिन् शिविरे उपविशन्तु अत्र वदन्तु तत्र वदन्तु गृहे सदा संस्कृतं वदन्तु। यथाशक्ति यथास्ति संस्कृता ईशा तथा नास्ति कापि भाषा अतिसुरम्या मनोहारिणी प्रतिष्ठिता ही अति एषा अस्तेषाम् एषा अतीव सरला अस्ति अद्य भवन्त स्वीकुर्वन्तु अत्र वदन्तु तत्र वदन्तु गृहे सदा संस्कृतं वदन्तु। आवश्यकता अस्ति इदानीं भारतभूमौ एतस्याः भारतदेशमेकीकर्तुम् अति आवश्यकता स्यामी अस्माभिः मदीया का आर्य अस्मि एतत् कथयन्तु यमी अस्माभिः वदनीया आर्य अस्मि एतत् कथयन्तु अत्र वदन्तु तत्र वदन्तु गृहे सदा संस्कृतं वदन्तु। वदिष्यन्ति संस्कृतं सम्यक् दशदिवसेषु एव भवन्त जयतु जयतु संस्कृतं वदन्तु प्रचारयन्तु भो श्रीमन्त सम्भाषणम् अत्र कुर्वन्तु भीति लज्जा आदि त्यजन्तु अत्र वदन्तु तत्र वदन्तु गृहे सदा संस्कृतं वदन्तु सम्भाषणम् अत्र कुर्वन्तु भीतिं लज्जामद्य त्यजन्तु अत्र वदन्तु तत्र वदन्तु गृहे सदा संस्कृतं वदन्तु। स्वागतमस्ति आगच्छन्तु अस्मिन् शिविरे उपविशन्तु अत्र वदन्तु तत्र वदन्तु गृहे सदा संस्कृतं वदन्तु। अति सुन्दरम् अति सुन्दरम् स्वागतं सर्वेषां कृते अद्य शिविरस्य द्वितीय दिवसः अद्य विचार करणीयं प्रथम दिवसे स्वपरिचयः स्वपरिचयः तु प्रथम आधारः वदनस्य कृते शिविरे किं मिलति चिन्तनं मिलति अहं केन प्रकारेण वक्तुं शक्नोमि इति शिविरस्य विशेषता। अतः मम अनुरोधः सर्वेषां कृते समयानुसारेण सर्वे आगच्छन्तु सार्ध अष्टवादनतः दशवादन पर्यन्तं शिविरे भवन्तु प्रथम द्वितीयः न वीडियो उद्घोटनं कृत्वा एव भवन्तु कारणं न यदि भवन्तः समक्षे भवन्ति तर्हि सुन्दरम् अति आवश्यकं तर्हि न वीडियो पिहितं करोतु अन्यथा सर्वदा उद्घोटनम् एव भवेत्। तृतीये ध्यानं दत्त्वा श्रवणं वदनस्य कृते विचारं करणीयं केन प्रकारेण शिविरं भवति कारणं शिविरस्य एकमात्र उद्देश्यम् अस्ति सरलरूपेण प्रस्तुति वदनस्य कृते आधारः सर्वे तु जानन्ति संस्कृतं संस्कृतज्ञः अस्मिन् शिविरे अपि सर्वे संस्कृतस्य एव न शोधार्थी अस्ति संस्कृत शिक्षिका अस्ति महाविद्यालय शिक्षकः वा शिक्षिका वा अन्य संस्कृत प्रेमिणः
अतएव जानन्ति सर्वे, परंतु प्रस्तुति कृते शिविरम चलति, अत्र विद्वतायाः कृते शिविरम नास्ति, केवलम शिविरम अस्ति संस्कृत धारा प्रवाह रूपेण वदनस्य कृते, वयम् केन प्रकारेण संस्कृत वक्तुम शक्नुमः एतस्य कृते शिविरम, अतएव शिविरे बारं बारं न आगमनम न गमनम, कारणम न प्रमाण पत्रम सर्वेषां कृते अस्ति, ये सदस्या प्रतिदिनं समयानुसारेण शिविरं भविष्यन्ति भवन्ति, द्वितीय न केवलं आगत्य वीडियो पिहितं कृत्वा अन्य कार्यं करिष्यति, परंतु अत्र आगत्य श्रवणं करिष्यन्ति, अशुद्धं शुद्धं किमपि वदनं केव न यदि अल्पम अपि वदिष्यति तर्हि तु प्रमाणपत्रं मिलिष्यति, सर्वे न अस्मिन् समापन समारोहः द्वाविंशति दिनांके भविष्यति, अर्थात शिविरस्य दशम दिवसे, एक दिन पूर्वम न एक दिन पूर्वम पुनरावृत्ति भविष्यति सम्यक रूपेण नवम दिवसे, अद्यतः न द्वाविंशति दिनांकतः प्रतिदिनम आगमनम तर्हि प्रमाणपत्रम, द्वितीय शिविरे अन्ते प्रतियोगिता भवति सर्वदा, एकः पुरस्कारः अस्ति सर्वोत्कृष्ट पुरस्कारः, सर्वोत्कृष्ट पुरस्कार अपि यदि सम्यक रूपेण यदि कोऽपि भविष्यति तर्हि मिलितुं शक्नोति इति गौरवस्य विषयः, अद्य सर्वप्रथम चिन्तनं प्रथम दिवसे स्वपरिचयः अभवत्, अतएव सर्वे सदस्याः वदन्तु स्वपरिचयः, अनुकरणम् अपि करणीयं, यथा अहं वदामि मम नाम डॉक्टर मुकेश कुमार ओझा अस्ति, अहं बिहार न प्रान्तस्य पाटलिपुत्रस्थ कंकड़बाग स्थित सरदार वल्लभ भाई पटेल मोहल्लायां निवसामि, मम जनकस्य नाम स्वर्गीय सिद्धेश्वर ओझा अस्ति, मम मातु नाम स्वर्गीय शांति देवी अस्ति, मम मातुलस्य नाम डॉक्टर वीरेंद्र शुक्ला अस्ति, मम पुत्रस्य नाम प्रत्युष शुभम अस्ति, मम पुत्री नाम पल्लवी किरण अस्ति, अहम बिहार संस्कृत संजीवन समाजस्य महासचिव अस्मि, अहम आधुनिको भव संस्कृतं वद राष्ट्रीय अध्यक्ष रूपेण अपि कार्यं करोमि, संप्रति भारती भवनस्य अपि लेखकः अस्मि, नालंदा खुला विश्वविद्यालय न स्नातकोत्तर कक्षायां कृते वर्गम अपि न करोमि, अर्थात तत्र संस्कृत विभागे अस्मि, अहम संप्रति संस्कृत संभाषणस्य शिविरं चालयामि, जने जने संस्कृत वदनस्य कृते, संप्रति अहम संस्कृत कार्यम अपि करोमि, अहम मुख्य रूपेण पहरपुर ग्रामस्य निवासी अस्मि, मम मंडलस्य नाम भोजपुर मंडल अस्ति, अहम संस्कृत प्रचारस्य कृते संभाषण शिविरं इतः ततः सर्वदा चालयामि, विश्व कल्याणाय संस्कृत भाषायां वदनस्य कृते शिविरं तु अति आवश्यकम् अस्ति, मम संस्कृत शिक्षकस्य नाम डॉक्टर रामविलास चौधरी महोदय अस्ति, यः पटना विश्वविद्यालय पूर्व संस्कृत विभागाध्यक्षः आसीत्, एतेन प्रकारेण रूपेण परिचयः, अतएव स्वविषये बृहद् रूपेण सम्यक् रूपेण वदनीयम् इति स्वपरिचयः, इतः अनन्तरम् अत्र तत्र न कुत्र उपरि वाक्यनिर्माणम्, अत्र तत्र कुत्र, अहम् अत्र न अत्र उपरि वाक्यम् अर्थात् समीपस्य कृते अत्र, वदनस्य कृते भवन्तः सम्यक् रूपेण ध्यानं दत्त्वा शृण्वन्तु, कारणं वयं सर्वे जानीमः अनुकरण द्वारेण वर्गं चलति, अत्र शब्दरूपस्य धातुरूपस्य आवश्यकता नास्ति, व्याकरणस्य आवश्यकता नास्ति, केवलं श्रवणम् आवश्यकता, प्रशिक्षक महोदय केन प्रकारेण वदति तथा अहम् अपि अनुकरणं कृत्वा वक्तुं शक्नोमि इति आत्मविश्वास द्वारेण भवन्तः वदन्तु, अतएव भवन्तः शृण्वन्तु अत्र उपरि वाक्यम्, अत्र समीपस्य कृते अत्र, दूरी कृते तत्र, प्रश्न भवति कुत्र, दशविंशति वाक्यम् यदि न आगच्छति तर्हि लघु बालकः इव अनुकरणं करणीयम्, अत्र समीपस्य अत्र विद्युत दीपं प्रज्वलति, अत्र एका लेखनी अस्ति, अत्र खादिका अस्ति, अत्र पुस्तकम् अस्ति, अत्र काष्ठफलकम् अस्ति, अत्र अहं धारापुरारूपेण संस्कृतं वदामि, अत्र संस्कृत संभाषण शिविरं चलति, अत्र प्रेमलता अस्ति न मथुरा मध्ये
प्रेमलता नास्ति अत्र न प्रेमलता अस्ति अत्र प्रकोष्ठः अस्ति अत्र वेजनम अस्ति अत्र स्वसत्याः चित्रम अस्ति अत्र वातायनम अस्ति अत्र कपाटम अस्ति अत्र एकः बालकः संस्कृत वदनस्य कृते प्रयासं करोति अत्र ध्यानम न न न चिंतनम केवलम वदनम न विचार करणीयम अहम वदामि यदि चिंता करिष्यति चिंतनम करिष्यति अहम शुद्धम वा शुद्धम तरी न वक्तुम शक्नोति एतेन प्रकारेण अत्र उपरि यदि समीपे कोऽपि अस्ति तस्य उपरि अत्र मम पुत्री अस्ति अत्र मम भार्या अस्ति अत्र अत्र फलम अस्ति अत्र व्यजनम अस्ति अत्र न आसंदिका अस्ति कुर्सी कृते आसंदिका अत्र आसंदिका अस्ति एतेन प्रकारेण अत्र उपरि वाक्य निर्माणम् अत्र तु अव्ययः अस्ति भवन्तः सर्वे जानन्ति एतेन प्रकारेण दूरीकृते तत्र तत्र भारद्वारम् अस्ति इंडिया गेट कृते भारद्वारम् तत्र भारद्वारम् अस्ति तत्र सर्वोच्च न्यायालय न्यायालय अस्ति तत्र राष्ट्रपति भवनम् अस्ति तत्र गोरगृहम् अस्ति तत्र गांधी क्षेत्रम् अस्ति तत्र महावीर मंदिरम् अस्ति तत्र अगमकुआं अस्ति तत्र तत्र गुरुद्वारा अस्ति इतन प्रकारेण दूरी दूरी कृते तत्र समीपस्य कृते अत्र प्रश्न भवति कुत्र कुत्र भवान् निवसति कुत्र कुत्र राम न कुत्र रामस्य जनकः निवासं करोति कुत्र एकः बालकः गत्वा संस्कृतं वदति कुत्र न कुत्र संस्कृत संभाषण शिविरं समयानुसारेण चलति न कुत्र न रागिणी वर्मा महोदया निवासं करोति कुत्र कुत्र न पिंटू महोदय निवासं करोति इतेन प्रकारेण कुत्र भवान कुत्र निवसति भवती कुत्र निवसति भवती जनकः कुत्र न भवत्याः जनकः कुत्र निवसति इतेन प्रकारेण अत्र तत्र कुत्र उपरि वाक्य निर्माणम् इतः अनन्तरं अपि अस्ति अद्य तु द्वितीय दिवसः अते इतः इतः अर्थः अस्ति न यहां से इतः अहम् गृहं गच्छामि इतः अहम् संभाषण शिविरे गच्छामि इतः अहम् महाविद्यालये गच्छामि इतः अहम् विद्यालये गच्छामि इतः अहम् गत्वा भोजनं करोमि इतः गत्वा अहम् जलं पिबामि इतः गत्वा अहम् पत्रं लिखामि इतः भवान् गृहं गच्छतु इतः भवान् न मार्गे गच्छतु इतः भवान् उद्याने गच्छतु इतः भवान् न भ्रमणस्य कृते इन्द्रप्रस्थनगरं गच्छतु इतः भवान् महावीर मन्दिरे गच्छतु इतः भवान् पटना विश्वविद्यालये गच्छतु अर्थात् इतः गच्छतु ततः आगच्छतु इतः अहम् गच्छामि इतः अहम् न महावीर मन्दिरं गच्छामि अत्र ध्यानम् न अन्य कृते गच्छतु न गच्छति परन्तु अहम् गच्छामि अहम् पठामि अहम् लिखामि अहम् वदामि अहम् हसामि एतेन प्रकारेण न इतः अहम् गच्छामि इतः पिंटू महोदयः गच्छति इतः रागिणी वर्मा महोदयः गच्छति इतः उपासना आर्या गच्छति इतः इतः एका बालिका गृहं गच्छति इतः सा बालिका गृहं गच्छति इतः न इतः प्रेमलता पाटलिपुत्रम् आगच्छति कारणं न प्रेमलता तु मथुरा नगरे निवसति अतः पाटलिपुत्रे आगच्छति इतः न पाटली इतः गच्छति इतः ततः प्रश्न भवति कुतः भवती कुतः आगच्छति इतः अनन्तरं ततः ततः अहम् आगच्छामि ततः एकः बालकः आगच्छति ततः रामः आगच्छति ततः भवती आगच्छति ततः भवान् आगच्छति ततः आगत्य अत्र संस्कृतं वदति ततः आगत्य एकः बालकः सरलरूपेण सम्यक् रूपेण गीतं गायति इतेन प्रकारेण दूरी कृते न ततः आगच्छति न नगरतः आगच्छति महावीर मन्दिरतः अहम् पूजां कृत्वा आगच्छामि गोरिया टोलीतः एकः बालकः कंकड़बागे आगच्छति हिमालयतः गंगा निसरति तः शब्द अन्ते यदि तः भवति तर्हि पृथक् कृते तः न नगरतः
नगरतः जना वस्तुनि क्रीडित्वा ग्रामे गच्छन्ति इतना प्रकारणतः इतः गच्छामि ततः गच्छामि कुतः भवान आगच्छति कुतः भवान आगत्य संस्कृतं वदति कुतः भवती आगच्छति एका बालिका कुतः आगत्य सम्यक रूपेण संस्कृतं वदति कुतः एषा महोदयः आगच्छति कुतः एषा महोदया आगच्छति कुतः एषा बालिका आगच्छति कुतः भवती आगत्य एकं सुन्दरं वाक्य निर्माणं करोति इतने प्रकारेण कुतः कुतः आगत्य भवती पठति कुतः आगत्य भवान पठति इतने प्रकारेण संभाषण शिविरे चिंतन भवति अधिकाधिक वाक्य निर्माण भवति अत्र न कोपि हिंदी वदति अतएव संस्कृत प्रवाह रूपेण न वार्तालापं भवति अतएव अधिकाधिक लाभ मिलति कुतः कुतः आगत्य एषा महोदया वा एषा महोदया सरल रूपेण संस्कृते सुंदरं गीतं गायति न कुतः आगत्य भवती वा भवान अत्र परस्परं संस्कृते वार्तालापं करोति इतने प्रकारेण इतः ततः कुतः उपरि वाक्य निर्माणं करणीयम् इतः अनन्तरं अद्य तु शिवरस्य द्वितीय दिवसः इतः अनन्तरं कर्ता ज्ञानम् उपरि पुनरावृत्ति बारं बारं पुनरावृत्ति बारं बारं अभ्यास यदि एक बारं भवान वा भवती लिखितवती तर्हि तु लाभः भवति अत्र चर्चा चलति अत्र श्रवणं वर्गं भवति संस्कृत वदनस्य कृते अति आवश्यकम् अस्ति भवान ध्यानं दत्त्वा शृणोतु सुप्त्वा सुप्त्वा लघु बालकः इव अनुकरणं करोतु अनुकरणं कृत्वा शुद्धं वा शुद्धं वदतु यदि अहम् आह्वानं करोमि भवान वदतु वा भवती वदतु बालिका वदतु अते पलायनं मा कुर्वन्तु गृहे मा गच्छन्तु न गृहे गत्वा भोजनं निर्माणं मा कुर्वन्तु भोजनं तु भविष्यति स्वयानन्तरं निर्माणं न समस्या तु किमपि नास्ति पूर्वमेव कार्यं करणीयम् अतएव प्रश्नः भवति अत्र न चर्चा भवति पुरुषस्य कृते स्त्रीलिङ्गस्य कृते निर्जीवस्य कृते यदि बालकः अस्ति तर्हि पुरुषः बालिका अस्ति तर्हि स्त्रीलिङ्गः न निर्जीवस्य कृते निर्जीव भवति अत्र ध्यानं व्याकरणस्य तु चर्चा न चलति परन्तु वदनस्य कृते यत् यत् आवश्यकम् अस्ति सर्वं पाठदानं भवति अतएव कर्ता उपरि अत्र विचारणीय एकस्य कृते यदि एकः अस्ति व्याकरण मध्ये तु भवति एकवचन परन्तु अत्र भवति एकस्य कृते अस्ति तर्हि समीपे कोऽपि अस्ति तर्हि एषः एषः बालकः पठति एषः बालकः लिखति एषः बालकः धावति एषः बालकः जलं पिबति एषः बालकः रसगोलकं खादति एषा बालिका अपि रसगोलकं खादति परन्तु स्त्रीलिङ्गस्य कृते अग्रे अहं पाठदानं करिष्यामि न बालिका चिन्ता न करणीया मम कृते रसगोलकं नास्ति रसगोलकं मिलिष्यति चिन्ता न करणीया न परन्तु ज्ञाने मिलिष्यति न अवश्यमेव न मिलिष्यति कारणम् अत्र मिष्टान्नस्य द्वारा न आपणं नास्ति अत्र ज्ञानम् आपणम् अस्ति अत्र अध्ययनस्य कृते चर्चा चलति अतएव एषः बालकः मोदकं खादति एषः बालकं जलं पिबति एषः बालकः मया सह संस्कृते वार्तालापं करोति एतेन प्रकारेण एषः उपरि चिन्तनं विना दशवाक्यं वदनं स्वमेव वदनस्य कृते उत्साहः मिलिष्यति शिविरं कथम् आवश्यकं सरलरूपेण ज्ञानं मिलति शिविरं वदनस्य कृते अतएव एषः बालकः गृहं गच्छति एषः बालकः अत्र संस्कृतं वदति एषः बालकः अत्र संस्कृतं लिखति एषः बालकः एषः महोदयः सरलरूपेण संस्कृतवदनस्य कृते प्रयासं करोति एषः न पठति केवलं पश्यति एषः बालकः न शृणोति केवलं अनुकरणं करोति एषः बालकं ध्यानं न ददाति केवलं कोलाहलं करोति इति तु शुद्धं नास्ति परन्तु यत् मनसा आगच्छति तर्वदनम् इति मम उद्देशं न चिन्तनम् अहं किं वदामि यथा न उदरे क्षुधा अस्ति मा पश्यतु अहं किं खादामि कति खादामि इति पश्यतु न किम् अस्ति न भोजने इति मा पश्यतु
अधिकम न आहारे व्यवहारे लज्जा न करनीया, अतएव आहारे व्यवहारे इतन प्रकार विद्या संग्रहणे संस्कृत वदने अपि न लज्जा न करनीया, इतन प्रकार सह दूरी कृते समीपस्य कृते एषः दूरी कृते सह, यदि कोऽपि दूरः अस्ति पुरुषः न जनकः न नरः पुरुषः मनुष्यः बालकः तर्हि दूरी कृते किं भवति सः समीपस्य किं भवति एषः, एषः उपरि कथितम् अस्ति एकम् यदि एकस्य उपरि वाक्यं निर्माणं भवन्तः कर्तुं शक्नुवन्ति भवान् कर्तुं शक्नोति भवती कर्तुं शक्नोति तर्हि अन्य उपरि वाक्य निर्माणम् अहं कथयामि एषः उपरि पूर्वं वाक्य निर्माणं करणीयम्, एषः बालकः गच्छति एषः बालकः वदति एषः बालकः खादति एषः बालकः धावति एषः बालकः इतस्ततः भ्रमति एषः बालकः मम मित्रम् अस्ति एषः बालकः न सर्वदा ध्यानं दत्त्वा संस्कृतं शृणोति एषः बालकः सर्वदा इतस्ततः भ्रमति एषः बालकः ध्यानेन संस्कृतवदनस्य कृते प्रयासं करोति इति तु एषः उपरि वाक्यनिर्माणम्। एषः उपरि यदि भवान् वा भवती वक्तुं शक्नोति तथैव सः उपरि अपि वक्तुं शक्नोति, केवलं ज्ञानं सः दूरी कृते, परन्तु पुरुषस्य कृते बालकस्य कृते महोदयस्य कृते शिक्षकस्य कृते छात्रस्य कृते अर्थ अपि ज्ञानम् आवश्यकम्। अतः सः बालकः पठति सः बालकः धावति सः बालकः लिखति सः बालकः जलं पिबति सः बालकः मोदकं खादति सः बालकः इतस्ततः भ्रमति सः बालकः गांधी क्षेत्रे गच्छति सः बालकः मन्दिरे गच्छति सः बालकः गुरुद्वारे न गुरुद्वारा मध्ये गच्छति सः बालकः भारतद्वारं द्रष्टुं गच्छति एतेन प्रकारेण सः बालकः गच्छति सः बालकः पठति, कारणम् अद्य तु द्वितीय दिवसः अस्ति अतएव लघु लघु वाक्यं ये न ये अधिकं शिविरं कृतानि सन्ति ते तु बृहद् बृहद् वाक्यम् अपि न वक्तुं शक्नुवन्ति, चिन्ता न करणीया। एतेन प्रकारेण एषः सः प्रश्नः भवति कः बालकः गच्छति, प्रश्नः अस्ति कः कः बालकः गच्छति कः बालकः पठति कः बालकः पाटलिपुत्रे निवसति कः महोदय इन्द्रप्रस्थे निवसति कः न कः कः अत्र संस्कृत संस्कृत सम्भाषणस्य प्रचारकरूपेण कार्यं कर्तुम् इच्छति कः महोदयः सरलरूपेण संस्कृत वदति कः महोदयः उत्तरप्रदेशे गृहविभागे न गृहविभागे सचिव रूपेण कार्यं करोति कः महोदयः अरविन्द महाविद्यालये महाविद्यालये पाठयति न कः कः महोदयः केन्द्रीय विद्यालये पाठयति एतेन प्रकारेण कः महोदयः नालन्दा खुला विश्वविद्यालये पाठयति कः न कः महोदयः प्रतिदिनं शिविरे समयानुसारेण आगच्छति कः महोदयः इतस्ततः न भ्रमति केवलं ध्यानं दत्त्वा शृणोति कः एतेन प्रकारेण प्रश्नः भवति कः बालकः गच्छति एषः बालकः गच्छति सः बालकः गच्छति भवान् गृहं गच्छति भवान् उपरि वाक्यं भवान् भवान् न पुरुषस्य कृते भवान् आप अर्थ भवति भवान् किं करोति भवान् किं खादति भवान् किं लिखति भवान् न भवान् कुत्र निवसति भवान् न कस्मिन् महाविद्यालये कार्यं करोति भवान् न इतस्ततः कथं न भ्रमति भवान् धाराप्रवाहरूपेण संस्कृतवदनस्य कृते प्रयासं कथं न करोति भवान् इतस्ततः न मा भ्रमतु भवान् न आगत्य सम्यक् रूपेण वाक्यनिर्माणं करोतु भवान् उपरि एतेन प्रकारेण भवान् तर्हि बालकः वा महोदयः छात्रः रमेशः कस्यापि उपरि वक्तुं शक्नोति, एतेन प्रकारेण न बालकः गृहं गच्छति न बालकः संस्कृतं वदति बालकः जलं पिबति बालकः रसगोलकं खादति बालकः इतस्ततः भ्रमति बालकः न मनसा संस्कृतं वदति बालकः न बालकः मया सह वदनस्य कृते प्रयासं करोति एतेन प्रकारेण बालकः उपरि वाक्यम्, अर्थात् प्रश्नः अस्ति कः उत्तरं मिलति एषः न सः बालकः भवान् यः गच्छ यः सः यः गच्छति सः यः सः
यह गच्छति सः बालकः अस्ति, यह लिखति सः मम लघु भ्राता अस्ति, यह न सम्यक रूपेण संस्कृतं वदति सः चंद्रकांत मिश्रः अस्ति, यह सुंदरं गीतं गायति सः कृष्णकांत मिश्रः अस्ति, यह प्रथम बारे शिविरे आगतवान अस्ति सः गौतम कुमारः अस्ति, यह धारा प्रवाह रूपेण संस्कृत वदनस्य कृते प्रयास करोति सः मोहम्मद अनस कुमारः अस्ति, मोहम्मद अनस अहमद अस्ति, न यह संस्कृत वदनस्य कृते बारं बारं शिविरे आगच्छति सः उग्रनारायण झा महोदय अस्ति, सः रामनाथ पांडे महोदय अस्ति। एतेन प्रकारेण वाक् निर्माणं चिंतनं विना अतएव अत्र तु प्रवाह मिलति अहम धारा प्रवाह रूपेण वक्तुं शक्नोमि इति तु आत्मविश्वासः जागरणं भवति संस्कृत संभाषण शिविरे। एतेन प्रकारेण न पुनः एक बारम अहम किंचित कथितुम इच्छामि, बालकः संस्कृतं वदति, बालकः चायं पिबति, बालकः प्रतिदिनं न विद्यालयं गच्छति, बालकः संस्कृतं शिविरे गत्वा वाक् निर्माणं करोति, मम रवम न आगच्छति। भवता रवम तो आगच्छति अर्जुन सिंह, भवान् पुनः आगच्छतु अर्जुन सिंह महोदय, भवता भवान् शीघ्रं पुनः आगच्छतु, तर्हि सम्यक् रूपेण आगमिष्यति। आम् महोदय, अत्र भवान् ध्यानं दत्त्वा शृणोतु, अहं तु वदामि, यदि त्रुटि भविष्यति तर्हि पिंटू महोदय कथयति, सुन्दरं लिखित्वा कच्छति, तर्हि तु न अहं जानामि न रवम आगच्छति गास्ति। अत्र ध्यानं पुरुषस्य कृते वाक् निर्माणं भवति, पुनः एकवारम् अहं कथयामि, पुरुषस्य कृते वाक् निर्माणं, शब्दः चलति बालकः, बालकः पठति, बालकः खादति, क्रिया परिवर्तनं करिष्यति तर्हि वाक् भिन्न भिन्न भविष्यति, बालकः धावति, बालकः लिखति, बालकः जलं पिबति, बालकः चायं पिबति, बालकः संस्कृतं शिविरे आगत्य धारा प्रवाह रूपेण संस्कृतं वदति, बालकः अत्र अस्ति, बालकः तत्र नास्ति, बालकः गृहे अस्ति, बालकः शिविरे अस्ति, बालकः न सरल रूपेण संस्कृत वदनस्य कृते प्रयासं करोति। एतेन प्रकारेण बालकस्य उपरि न वाक्य निर्माणं, न एतेन प्रकारेण पुरुषस्य उपरि अहम् एकवारं पुनः पुनरावृत्ति करोमि, चिन्ता न करणीया, पुरुषस्य कृते किं किम् अस्ति, एषः उपरि वाक्यनिर्माणं, सर्वप्रथमः ध्यानं दातु समीपस्य कृते, एषः न एषः अस्ति समीपस्य कृते, दूरे कृते सः अस्ति, एषः बालकः पठति, सः बालकः पठति, प्रश्नः भवति कः बालकः पठति, भवान् न संस्कृतं पठति वा संस्कृतं वदति, न बालकः संस्कृतं वदति, यः वदति सः मम न मम पुत्रः अस्ति, यः लिखति सः मम न मम मित्रम् अस्ति, यः गच्छति सः बालकः अस्ति, यः धावति सः मम भ्राता अस्ति। एतेन प्रकारेण एकम् अहम् अनुरोधं कर्तुं पुनः इच्छामि, वीडियो उद्घाटनं कृत्वा एव भवन्तः भविष्यन्ति तर्हि अधिकं सुन्दरम्, न बारं बारं अहं तु प्रशिक्षकः अस्मि, मन अतएव न अहं यत् कथयामि तस्य उपरि अनुशासनहीनता अपि भविष्यति, अति आवश्यकम् अस्ति तर्हि पिहितं करोतु, परन्तु न ध्यानं दत्त्वा शृण्वन्तु। एतेन प्रकारेण एषः उपरि न एषः उपरि अहं वाक्यं पुनः वदामि, एषः बालकः गृहं गच्छति, एषः बालकः अत्र संस्कृतं वदति, एषः महोदयः संस्कृतं लिखति, एषः बालकः न वदति केवलं लिखति। अस्माकं मध्ये अनिल महोदयः आगतवान्, न अहं हृदयेन स्वागतं करोमि। एतेन प्रकारेण एकम् उपरि वाक्यं, तत्पश्चात् दूरी कृते किं भवति, सः बालकः गृहं गच्छति, सः बालकः जलं पिबति, सः बालकः मोदकं खादति, सः बालकः इतस्ततः भ्रमति, सः बालकः सरलरूपेण संस्कृतं वदति। एतेन प्रकारेण सः उपरि वाक्यम्, एषः सः, प्रश्नः भवति कः बालकः पठति, कः बालकः गच्छति, कः बालकः लिखति, कः बालकः धावति, कः बालकः जलं पिबति, कः बालकः इतस्ततः भ्रमति, कः बालकः आगत्य सरलरूपेण स्वविचारं प्रकटीकरोति, कः बालकः न
किंचित वक्तुम इच्छति कह बालकः समय अनुसारेण शिविरे आगच्छति एतेन प्रकारेण प्रश्नः भवति कः उत्तरं मिलति एषः बालकः प्रतिदिनं शिविरे आगच्छति एषः बालकः प्रतिदिनं आगत्य वदनस्य कृते प्रयासं करोति एषः बालकः जलं पिबति एषः बालकः फलं खादति सः बालकः मन्दिरे गच्छति सः बालकः न संस्कृतं वदति सः बालकः न एकं पत्रं लिखति इदानीन्तरं भवान् आप भवान् किं करोति भवान् कुत्र निवसति भवान् न कथं संस्कृतं वदनस्य कृते आगच्छति भवान् हृदयेन संस्कृतं वदति भवान् इतस्ततः न भ्रमति भवान् ध्यानं दत्त्वा शृणोति एतेन प्रकारेण भवान् उपरि तत्पश्चात् न ए बालकः उपरि अहं कथितवान् यः सः यः पठति सः बालकः यः गच्छति न जो पढ़ता है वह लड़का है यह पठति सः बालकः यः गच्छति सः मोहनः यः अत्र प्रतिदिनं शिविरे आगत्य उत्साहवर्धनं करोति सः मम मित्रं यः न शनैः शनैः वदति सः अपि सम्यक् रूपेण संस्कृतं वक्तुं शक्नोति एतेन प्रकारेण पुरुषस्य उपरि वाक्निर्माणं पुरुषस्य उपरि बालकस्य उपरि न मनुष्यस्य उपरि अर्थात व्याकरण मध्ये पुलिङ्गस्य उपरि अत्र विशेषता एकस्य विसर्गः लगति यः सः कः भवान् केवलम् अपादः अस्ति बालकः रामः मोहनः एतेन उपरि एतस्य उपरि वाक्निर्माणम् इतः अनन्तरं भवति सः कः बालकः पुरुषस्य उपरि एतेन प्रकारेण यथा पुरुषस्य उपरि वाक्निर्माणं भवितुं शक्नोति तथैव स्त्रीलिङ्गस्य उपरि वाक्यनिर्माणं भवितुं शक्नोति यथा प्रश्नः भवति पुरुषस्य कः गच्छति परन्तु यदि बालिका अस्ति महोदया अस्ति न महिला अस्ति शिक्षिका अस्ति छात्रा अस्ति तर्हि भवति न का बालिका गृहं गच्छति का बालिका संस्कृतं वदति का बालिका न का बालिका मधुरं गीतं गायति का बालिका इतस्ततः भ्रमति का बालिका प्रतिदिनं शिविरे आगच्छति का बालिका या का महिला का महोदया न प्रति शिविरे आगच्छति प्रतिदिनं आगच्छति एतेन प्रकारेण बालिकायाः कृते स्त्रीलिङ्गस्य कृते प्रश्नः भवति का उत्तरं मिलति समीपे यदि अस्ति तर्हि एषा बालिका संस्कृतं वदति एषा महिला संस्कृतं वदति एषा शिक्षिका संस्कृतं वदति एषा बालिका प्रतिदिनं हृदयेन वदनस्य कृते प्रयासं करोति एषा बालिका खादति एषा बालिका पठति एषा बालिका धावति एषा बालिका पत्रं लिखति एषा बालिका जलं पिबति एषा बालिका इतस्ततः भ्रमति इत्यनेन प्रकारेण एषा उपरि समीपे यदि अस्ति तर्हि एषा भवति दूरे अस्ति तर्हि सा बालिका जलं पिबति सा बालिका गृहं गच्छति सा बालिका संस्कृतवदनस्य कृते प्रयासं करोति सा बालिका प्रतिदिनं शिविरे आगच्छति सा बालिका आगत्य सम्यक् रूपेण संस्कृतं वदति इत्यनेन प्रकारेण अधिकाधिक वाक्निर्माणम् अधिकाधिक वाक्निर्माणं भवति तर्हि वदने सरलता मिलति न एतेन प्रकारेण अहं पुरुषस्य कृते बालकः तर्हि स्त्रीलिङ्गस्य कृते बालिका बालिका गृहं गच्छति न बालिका संस्कृतं वदति बालिका मोदकं खादति बालिका जलं पिबति बालिका भोजनं निर्माणं करोति बालिका इतस्ततः न भ्रमति बालिका ध्यानं दत्त्वा शृणोति बालिका वदनस्य कृते प्रयासं करोति एतेन प्रकारेण बालिका तत्पश्चात् या सा या पठति सा बालिका या लिखति सा महिला या वदति सा न या सम्यक् रूपेण शिविरे आगच्छति सा न रागिणी महोदया न तर्हि एषा सा न बालिका का प्रश्न भवति का एतेन प्रकारेण पुरुषस्य उपरि वाक्निर्माणम् अभवत् स्त्रीलिङ्गस्य उपरि वाक्निर्माणम् अभवत् अत एव अद्य द्वितीय शिविरः द्वितीय दिवसः दयानन्द सरस्वती स्मृति 10 दिवसात्मक संस्कृत सम्भाषण शिविरस्य
राष्ट्रीय संस्कृत सभा संस्कृतस्य अद्य द्वितीय दिवस अत अहम पाठितवान अत्र न इतः ततः कुतः उपरि पाठितवान तत्पश्चात पुरुषस्य उपरि आत्मनिर्माणं कृतवान एषः सः कः भवान बालकः यः पठति सः बालकः अस्ति तत्पश्चात बालिकायाः कृते महोदया कृते स्त्रीलिङ्गस्य कृते वाक्य निर्माणं कृतवान का पठति या पठ न का पठति एषा पठति सा पठति बालिका पठति भवती पठति न या पठति सा न बालिका अस्ति इतेन प्रकारेण किञ्चित् शब्दस्य उपरि चर्चा अभवत् इति सौभाग्यः अस्मिन् शिविरे सम्प्रति अस्माकं मध्ये अनिल महोदय अस्ति मम तु इच्छा अस्ति एषः महोदय अपि किञ्चित् विचारं प्रकटीकरोतु ॐ सं नः मित्र सं वरुण सं नो भवतु वर्यम न इन्द्रो विष्णुरुक्रम नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रथमं स्वामेव प्रत्यक्षं ब्रह्म विश्यामि इत्थं वदिष्यामि भवतु मा भवतु वक्तारम् ॐ शान्ति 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 अत्र उपस्थिताः मुकेश मोजा महोदय रवम रवम मध्ये बाधा आगच्छति पुनः सुधारं करोतु रवम नागच्छति आगच्छति रवम आगच्छति आगच्छति शोभनम् सकृतस्य शिविरम् अत्यन्तमहत्पूर्णं शिविरमाध्यमेन अस्माभिः संस्कृतस्य ज्ञानं प्राप्तव्यम् अस्ति ये सर्वे संस्कृतशिक्षार्थिनः सन्ति शिविरार्थिनः सन्ति तेषाम् अभ्यासः ईदृशः भवेत् यत् सर्वे दशदिवसेषु संस्कृतं वक्तुं समर्थाः भवन्तु अस्य कृते अनेकविधय अत्र मुकेशमहोदयेन शिक्षितः संस्कृतस्य परिज्ञानाय आवश्यकं यत् यदपि अत्र पाठ्यते सरलरूपेण तस्य सम्यक् अभ्यासः भवेत् अभ्यासस्य कृते प्रत्येकं छात्रं पुस्तिकात्रयं रक्षेत् एकस्मिन् प्रतिदिनं लिखेत् यदपि पाठ्यते तथा प्रतिदिनं गृहकार्यार्थं किञ्चित् रूपेण देयं यस्य अभ्यासः गृहे गत्वा जनाः कर्तुं शक्नुवन्ति तस्य निरीक्षणार्थम् आगामिदिवसे स दास्यति कोऽपि वरिष्ठप्रचारकः तस्य निरीक्षणं कृत्वा मार्गदर्शनं कर्तुं शक्नोति इत्थं यदि पुस्तिकात्रयं भविष्यति तर्हि एकस्मिन् उपरि लिखिष्यति एकस्मिन् उपरि गृहकार्यं करिष्यति पुनः आगामिदिवसे अन्यस्मिन् पुस्तिकायां गृहकार्यं करिष्यति सर्वे पुस्तिका दास्यन् गृहे गतस्य निरीक्षणं करिष्यति व्यवस्था भविष्यति मुकेश ओझा महोदयाय निवेदयामि अनेन संस्कृतस्य अभ्यासः सम्यक् रूपेण चलिष्यति तथा जनाः अधिकाधिकं लाभं प्राप्स्यन्ति इति मम विचारः पुनश्च येऽपि संस्कृतशिक्षार्थिनः सन्ति ते सङ्कल्पं गृह्णन्तु यत् परस्परं संस्कृतमाध्यमेन प्रतिदिनं वार्तां कुर्वन्तु अधुना चतुर्भाषस्य युगः अस्ति अतः किमपि काठिन्यं नास्ति येऽपि संस्कृतज्ञाः सन्ति तैः सह सदा संस्कृतमाध्यमेन एव वार्ता
वार्तां कुर्वन्तु सर्वे संभ्रम गृह्णन्तु। यदि संकल्पम अस्माकं संकल्प दृढ़ न भविष्यति तरी अस्मिन् प्रगति नैव भविष्यति। अतः दृढ़ संकल्पम गृहीत्वा सर्वे कार्यं कुर्वन्तु यत् वयं परस्परं संस्कृत माध्यमेन एव वार्तां करिष्यामः। पुनः चिंतनं संस्कृत माध्यमेन एव करिष्यामः अनिवार्य रूपेण। यदपि ते भिन्ते भवतु तस्य उपरि पाठितं कः कारिता किम् अभ्यासः गृहीतः करणीयमस्ति, गृहकार्यमपि सम्यक् रूपेण सर्वे कुर्वन्तु, अभ्यासेन विद्यायाः सिद्धिर्भवति। अभ्यासः सर्वाधिकं महत्वपूर्णम्। सर्वे अभ्यासं कृत्वा 10 दिवसेषु संस्कृतं वक्तुं समर्थाः भविष्यन्ति। अस्माकम् आचार्यः संस्कृतस्य आचार्य आचार्य कपिलदेवसरं महोदय कथयति अस्मा यत् अहं चतुर्विंशति होरामध्ये संस्कृतं संस्कृते वक्तुं करिष्यामि। अस्य कृते तस्य सङ्गे एव चतुर्विंशतिहोरापर्यन्तं निवसति अस्म, सर्वदा संस्कृतं वदति अस्म, संस्कृते चिन्तनं करोति अस्म। इत्थं यदि 10 दिवसे एव अस्माभिः संस्कृतं वदनीयमस्ति तर्हि अभ्यासः सम्यक् रूपेण करणीयः। प्रतिदिनं लेखनं करणीयं, चिन्तनं करणीयं, वाचनं करणीयं, परस्परं करणीयं, यदपि भविष्यति भवता शिक्षा एतदर्थमेव यत् शङ्कायाः निवारणं शनै कुर्वन्तु। सङ्कोचं यदपि शङ्का भवेत् तद् तत्काले एव पृच्छतु, अथवा यत् गृहकार्यं करोति तस्मिन् एव पीत्वा ददातु। तस्य समाधानं बहिष्प्रचारकेन यदि करिष्यते तर्हि सम्यक् मार्गदर्शनं भविष्यति, सम्भाषणे गतिरागमिष्यति। अस्माकं लक्ष्यम् इदं यत् भवतः साफल्यं मिलेत्, भवन्तः संस्कृतसम्भाषणे दक्षाः भवन्तु। अस्मिन्नेव अस्माकं शिबिरस्य साफल्यमस्ति। अस्य कृते अस्माभिः सर्वदा चिन्तनीयं यत् कथमिदं सम्भवः भविष्यति, तथा सर्वविधम् अस्य कृते कार्यम् अस्माभिः करणीयम् अस्ति। अहं मुकेशोजामहोदयं निवेदयामि यत् अग्रे पूर्वमेव गमिष्यामि। धन्यवादः, धन्यवादः। भवान् अति सम्यक् विचारं प्रकटीकृतवान्। अभ्यासः तु आवश्यकं, कारणं कृते प्रयत्ने किं न लभेत। यदि अत्र पाठदानं भवति किञ्चित् तर्हि तु पुनरावृत्ति वारं वारं, पुस्तिकात्रयं निर्माणम् अति आवश्यकम्। अत्र पाठदानं भवति किञ्चित् लेखनं, तत्पश्चात् पुनरावृत्ति करणीयं, पुनः शुद्धता अन्य पुस्तिकायां मध्ये भवेत्। अत एव भवन्तः वा भवत्यः यदि किञ्चित् लिखित्वा वाट्सप् उपरि प्रेषणं करिष्यति तर्हि अहं निरीक्षणम् अपि करिष्यामि। अनिल महोदयस्य विचारः अति सम्यक् अस्ति, कारणं सङ्कल्पं तु आवश्यकं। संस्कृतैः सह या संस्कृत ज्ञातारः सन्ति तेषां न तया सह तु वार्तालाप संस्कृते न भविष्यति तर्हि सुन्दरम्। अत एव मम मित्रं डाक्टर् अनिल कुमार सिंह महोदय सम्यक् रूपेण विचारं दत्तवान्, कारणं समयः तु अल्पम् अस्ति, 10 दिवस मध्ये एव संस्कृते वदनम् आवश्यकम्।
अतएव वारं वारं पुनरावृत्ति न भविष्यति, अभ्यास न भविष्यति, गृहे चिंतनम न भविष्यति, तर्हि तु न अल्प समय एव अधिकाधिक संस्कृते वदनस्य अभ्यास न भविष्यति। पुनरावृत्ति तु भवति प्रतिदिनं पूर्वं यदि, परन्तु गृहकार्ये न, गृहकार्यं तु यत् अस्ति अत्र पाठदानं भवति, वाक्निर्माणं करणीयम्, अत्र उपरि दश वाक्यम्, अत्र तत्र कुत्र अहं पाठितवान्, इतः ततः कुतः अहं पाठितवान्, स्वपरिचय पाठितवान्, तत्पश्चात् एषः सः कः, भवान् न भवान् बालकः, रामः, यः सः उपरि दश दश वाक्य निर्माणं करणीयं। तदनन्तरं न बालिकायाः कृते एषा सा का भवति बालिका या सा, एतेन प्रकारेण भिन्न भिन्न वाक्यं यथा एषः गच्छति, एषः बालकः प्रतिदिनम्, इतः गच्छति, एषः बालकः, न लघुवाक्यं बृहद्वा यथा शक्ति तथा न प्रयास यदि भवन्तः करिष्यन्ति भवत्यः करिष्यन्ति तर्हि शीघ्रातिशीघ्रं लाभः प्राप्तम्। अहम् अति आभारी भवान् आगत्य स्वविचारं प्रकटीकृतवान्। इतः अनन्तरम् अहं विचारं करिष्यामि, अन्य यदि कोऽपि अस्ति अस्माकं मध्ये। मिथिलेश झा महोदय अपि वरिष्ठ संस्कृत प्रचारकः न, सर्वदा केन प्रकारेण भवन्तः वदिष्यन्ति सरल रूपेण संस्कृतम्, एषः महोदय अपि किञ्चित् अस्मिन् विषये किञ्चित् कथिष्यति। मिथिलेश झा महोदय, एषः संरक्षकः, मम मित्रं, वरिष्ठ संस्कृत प्रचारकः, प्रेरणा न स्रोतः एषः महोदय, न अस्माकं कृते अपि प्रेरणा दत्तवान् एषः महोदय, आगत्य स्वविचारं प्रकटीकरोतु। नमो नमः सर्वेभ्यः। पुनः अद्य कथम् अस्माभिः संस्कृतं भाषणीयम् इति इत्यस्मिन् विषये वयम् अत्र सम्मिलिताः। अस्माकं मित्रवर्येण कथितं यत् सर्वदा संस्कृतस्य प्रयोगः करणीयः इति, एवं केवलं दर्शयितुं न, आत्मप्रेरणा भवति। भवन्तः यदि इच्छन्ति, आत्मना इच्छन्ति, ये के अपि अत्र प्रतिशिबिरम् आगच्छन्ति इत्यस्य इति एतत् प्रदर्शयति यत् एते आत्मना इच्छन्ति इति। वयं सर्वे कथयामः यत् दश दिवसेषु संस्कृतं वक्तुं दशदिवसानाम् एव प्रयासः इति सम्भवं नास्ति। दश दिवसेन भवन्तः सम्यक् रूपेण केवलम् अस्माकम् उद्देश्यं भवति भवतां हृदये या भीतिः अस्ति, या लज्जा अस्ति, सा लज्जा दूरी भवेत्, सा भीति दूरी भवेत् इति अस्माकम् उद्देश्यम् एतत् एव। वयं जानीमः यावत् अहं संस्कृतं वदामि, यावत् अस्माकम् अनिल् कुमार सिंह महोदयः संस्कृतं वदति, यावत् अस्माकं मुकेश कुमार ओझाल महोदयः संस्कृतं वदति, तावत् संस्कृतं भवन्तः अपि जानन्ति, वयमपि तावत् एव संस्कृतं जानीमः यावत् भवन्तः जानन्ति। अस्मत्सु कोऽपि महान् विद्वान् न, अस्मत्सु कोऽपि संस्कृतस्य किं कथयाम संस्कृतस्य महान् ऋषिः न, वयं सर्वे तथा एव स्मः यथा भवन्तः सन्ति अथवा भवत्यः सन्ति। तावदेव ज्ञानम् अस्माकम् अपि वर्तते यावद् ज्ञानं भवतीनां भवतां वा पार्श्वे अस्ति, ततः अधिकं न। वयमपि केवलम् अहं किञ्चित् वयं किञ्चित् वक्तुं पारयामः इत्यस्य एकः एव आधारः अस्ति यद् वयं सर्वे हृदयतः संस्कृतं वक्तुं प्रयासं कृतवन्तः इति। भवन्तः हृदयतः आगच्छन्ति, सर्वे इच्छन्ति यत् संस्कृतं वक्तुं समर्थाः भवामः इति, किन्तु भवन्तः हृदयतः प्रयासं न कुर्वन्ति। अत एतदर्थम्
अस्मा यह वस्तुतः संस्कृतम वक्तुम इच्छन्ति, संस्कृते भाषणम कर्तुम इच्छन्ति हृदयतः, तरही भवन्तः संस्कृते एव स्वप्नम अपि द्रक्ष्यन्ति। वयम अपि यदा यदा भवन्तः यथा भवन्तः सन्ति तदा वयम अपि आस्म तदा वयम संस्कृते एव स्वप्नम पश्यामः स्म। संस्कृते एव यदि हृदयतः भवन्तः एषिष्यन्ति तरही, यदि एवम एव आगच्छन्ति केवलं तत्तु केवलं द्वि होरा पर्यन्तं दस दिवस पर्यन्तं वयं संस्कृतं वक्तुं तत् सम्भवं नास्ति, कामपि भाषां वयं वक्तुं न पारयिष्यामः। अतः भवन्तः अस्माकं शिबिरस्य उद्देश्यम् एतदेव वर्तते, भवतां हृदये अस्माकं मनसि या एषा धारणा अस्ति यत् संस्कृतं कठिनम् अस्ति, तत् साधारणा कथं दूरी भवेत् इत्यस्य कृते शिबिरस्य आयोजनं भवति। भवन्तः यथा कदापि यदा अपि कदाचित् संस्कृत छात्रेण अथवा संस्कृत मित्रेण अथवा या संस्कृतं नापि जानाति तेन सह मिलति, भवन्तः संस्कृतं वदन्तु, हसितुमपि पारयन्ति। वयं संकोचं स्वीकुर्मः यत् मम वार्तां श्रुत्वा अस्माकं वार्तां श्रुत्वा यदि कश्चित् हसति तर्हि वयं संकोचं अनुभवामः यत् अहं संस्कृतं वदामि एषः हसति पश्यति किमर्थं हसति, सः हसतु। एकः अस्माकं गुलाम दस्तगीर आसीत् सः कथयति स्म ददतु ददतु गाली वदामि संस्कृतम् अहं, का सः किमपि करोतु, यदि अस्माकं मनसि एषा विश्वासः अस्ति एषा इच्छा अस्ति यत् अहं संस्कृतं वक्तुम् इच्छामि इति, तर्हि जनाः किमपि चिन्तयतु चिन्तयति चिन्तयन्ति चिन्तयन्तु अहं संस्कृतं वदिष्यामि इति, अहं संस्कृतं लिखिष्यामि वदिष्यामि लिखिष्यामि इत्यस्मिन् विषये न कथयामः लिखिष्यामि इति। अतः भवन्तः एतद् विषये चिन्तयन्तु, यः आत्मना हृदयतः भवन्तः संस्कृतं वक्तुम् इच्छन्ति तर्हि अन्यः कोऽपि चिन्तयति किमपि चिन्तयति चिन्तयतु अहं संस्कृतं वदिष्यामि इति, तर्हि अवश्यं भवन्तः सफली भविष्यन्ति इति अस्माकं धारणा। अतः सर्वप्रथम प्रथमम् एव स्वयमेव अभ्यासः करणीयः, स्वयमेव एतादृशः संकल्पः भवेत् यत् अहं वदिष्यामि इति, यदि संकल्पः भविष्यति तर्हि भवन्तः स्वप्ने अपि संस्कृतं द्रक्ष्यन्ति, स्वप्ने अपि केनापि सह संस्कृतं वदिष्यन्ति इति। अनेके अत्र सन्ति यत् पुनः पुनः आगच्छन्ति, अहं चिन्तयामि यत् एतेषाम् अस्माकं शिबिरे प्रथमवारं शिबिरं गतवान् आसम् संस्कृतसम्मेलने संस्कृतसाहित्यसम्मेलने, तर्हि अनेके आगतवन्तः, तत्रापि 50 जनाः आसन् किन्तु कोऽपि संस्कृतं न वक्तुं समर्था अवत्। तत्र अहमपि मम मित्रम् अनिल कुमार सिंह अपि गच्छति स्म, वयं सर्वेषु दिवसेषु न गतवन्तः, अस्माकं तथा पूर्वं ज्ञानमेव न आसीत् संस्कृतस्य अपि शिबिरं चलति, संस्कृतं कोऽपि वक्तुं शक्नोति इति अपि आश्चर्यस्य विषयः आसीत्। संस्कृतत्तु केवलं शास्त्रस्य भाषा इति वयमपि जानीमः अस्मि सर्वे जानन्ति, वयं तदा अभ्यासं कृतवन्तः, वयं तत्र एकस्मिन् एव संयोगवशात् एकस्मिन् एव नावासे वयम् आवां निवसावः आस्वः एकस्मिन् एव निवासे, तत्र मीठू लॉज इत्यत्र वयं निवसावः आस्व, तत्र वयम् आवाम् आरम्भं कृतवन्तो तत् यत्किमपि भवतु संस्कृते भाषणीयम् इति। तर्हि अथवा वयमपि विद्यालये गच्छामः स्म, सर्वे हसन्ति अरे किं वदति किं वदति, किन्तु तेषु एव
अस्माकं मौजा महोदयं पश्यतु अस्य हृदये इच्छा आसीत् तत् अहं संस्कृतं वदिष्यामि इदानीं ओझा महोदय भवति अन्ये अपि अस्माकं कानिचित् मित्राणि आसन् ते संस्कृते वक्तुं पारयन्ति स्म पारितवन्तः भवन्तः अपि अवश्यमेव पारिष्यन्ति भवन्तः वयं वदिष्यामः केचित् हसिष्यन्ति हसन्तु किन्तु वयं यत् प्रयासं करिष्यामः तस्य कृते तस्मिन् प्रयासे वयम् अवश्यमेव सफला भविष्यामः इति अहं मन्ये इति भवन्तः अपि सफलाः भवन्तु प्रयासं कुर्वन्तु अनर्गलं प्रयासं कुर्वन्तु अनर्गलां भाषां वदन्तु आवश्यकता नास्ति यत् अहं शुद्धमेव भविष्यामि अहं सत्यमेव अतः सत्यस्य आवश्यकता नास्ति अत्र आवश्यकता अस्ति तत् वयं यावत् पागलाः भविष्यामः तदा तावत् वयं वक्तुं न पारयिष्यामि अतः पागलवत् वयम् अस्माभिः व्यवहरणीयं संस्कृतसम्भाषणस्य कृते एवमेव चिन्तनीयं भवन्तः अवश्यमेव सफलाः भविष्यन्ति इति अहं मन्ये भवन्तः इदानीन्तरम् अभ्यासं कृतवन्तः तस्य अभ्यासं पुनः कुर्वन्तु इति धन्यवादः तावत् रोटिका निर्माणार्थं गच्छामि अत्र एव कृतं रोटिका निर्माणं करोमि भवन्तः कुर्वन्तु शोभनं वदिष्यन्ति संस्कृतं हि सम्यक् दश दिवसेषु एव भवन्तः जयतु संस्कृतं वदन्तु प्रचारयन्तु भो श्रीमन्तः सम्भाषणम् अत्र कुर्वन्तु भीति लज्जा अद्य त्यजन्तु अत्र वदन्तु तत्र वदन्तु गृहे सदा संस्कृतं वदन्तु संस्कृतं तु सर्वत्र वदनम् आवश्यकं केवलं शिविरे भवन्तः यदि वदिष्यन्ति तर्हि तु लाभः न ये न मिथिलेश झा महोदय अनिल सिंह महोदय तु विचारः स्पष्टं संस्कृतवदनस्य कृते सर्वदा चिन्तनं शुद्धम् अशुद्धं न ध्यानं दत्त्वा एव वाक्निर्माणम् अत्र वाक्निर्माणं पुरुषस्य उपरि भवति एषः सः कः भवान् भवान् रामः बालकः अहम् इच्छामि अस्य उपरि राज्ञीवर्मा महोदया किञ्चित् न वाक्निर्माणं करिष्यति भवन्तः शृण्वन्तु क्षम्यतां महोदय मोहम्मद् अनस हस्तम् उत्थानं करोति किं करोति हस्तम् उत्थानम् अच्छा सुन्दरम् मोहम्मद अनस किञ्चित् वदतु सर्वेभ्यो नमो नमः कृते सर्वेभ्यो कृते नमो नमः वदतु सर्वप्रथमम् अहं पिण्टू महोदये धन्यवाद ज्ञापयामि तदनन्तरं समस्त आदिनिको भव संस्कृत वदम सर्वे संचालकाभिमुखे धन्यवाद ज्ञापयामि एषा मम संस्कृत शिक्षणस्य अवसर दत्तवान् महर्षि दयानन्द सरस्वती स्मृति दश दिवसात्मक अन्तर्जालीय माध्यमे चलति अहं बहु प्रसन्ना अस्मि धन्यवाद जयतु संस्कृतं जयतु भारत अति सुन्दरम् अति न भवान् प्रतिदिनम् आगमिष्यति अवश्यमेव लाभ प्राप्तं करिष्यति शनैः शनैः भवान् अन्य अपि वक्तुं शक्नोति चिन्ता न राज्ञीवर्मा महोदय सुन्दरं भवान् आगच्छति इति मम कृते न शिविरस्य कृते गौरवस्य विषय धन्यवाद सर्वेषां कृते नमो नमः अहं किञ्चित् वक्तुम् इच्छामि अत्र केन प्रकारेण संस्कृतवदनस्य कृते संस्कृतभाषणस्य कृते वातावरणं प्रस्तुति भयेव संस्कृतवदनस्य कृते परस्परं वार्तालापम् आवश्यकम् अत्र अहम् अत्र संस्कृतभाषणं शिविरे आगत्य अति प्रसन्न अस्मि एकः पत्र अस्ति ऋग्वेदे ऋग्वेदस्य ॐ
पूर्णमद पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। अतः अद अर्थात तत् तत् परम ब्रह्म ब्रह्मपूर्णम् इदम् इदम् अर्थात् एतत् अर्थात् इदम् इदं जगत् रूपं ब्रह्म अपि पूर्णम् पूर्णात् पूर्णम् उदच्यते उदच्यते अर्थात् उद्गच्छति उद्भवति इदं जगत् रूपं तस्मात् परब्रह्मण उद्भूतम् पूर्णस्य पूर्णम् आदाय एव अवशिष्यते अर्थात् पूर्णात् पूर्णस्य ग्रहणे पूर्णम् एवम् अवशिष्टं भवति शेष अपि पूर्णं भवति। ओम शांति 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 धन्यवाद। सुन्दरं सुन्दरं ये अस्ति शैलेन्द्र सिन्हा महोदय अस्ति किम्? सम्प्रति तु नास्ति, सम्प्रति महेश मिश्र महोदय अस्ति। महोदय एकं गीतं गायामि। अच्छा गीतं किं गीतं? गीतं किं गीतं? कालिदासो जने जने। गायतु ठीक सुन्दर गायतु एकं गीतं इच्छा अस्ति तर्हि गायतु। कालिदासो जनी जनी कंठे कंठे संस्कृतम् कालिदासो जनी जनी कंठे कंठे संस्कृतम् ग्रामे ग्रामे नगरे नगरे गेहे गेहे संस्कृतम् कालिदासो जने जने कंठे कंठे संस्कृतम् सरला भाषा मधुरा भाषा दिव्य भाषा संस्कृतम् सरला भाषा मधुरा भाषा दिव्य भाषा संस्कृतम् मुनि जने वाणी कवि जने वाणी प्रिय जने वाणी संस्कृतम् कालिदासो जने जने कंठे कंठे संस्कृतम् कालिदासो जने जने कंठे कंठे संस्कृतम् वसतो वसतो रामचरितम् प्रियजने भाषा संस्कृतम् वसतो वसतो रामचरितम् प्रियजने भाषा संस्कृतम् स्थाने स्थाने भारत देशे सदने सदने संस्कृतम् कालिदासो जने जने कंठे कंठे संस्कृतम् मुनि जने वांछा कवि जने वांछा प्रिय जने वांछा संस्कृतम् मुनि जने वांछा कवि जने वांछा प्रिय जने वांछा संस्कृतम् वदने वदने कार्य क्षेत्रे वार्तालापे संस्कृतम् कालिदासो जने जने कंठे कंठे संस्कृतम् ग्रामे ग्रामे नगरे नगरे गेहे गेहे संस्कृतम् कालिदासो जने जने कंठे कंठे संस्कृतम् धन्यवाद। इतानन्तरं पुरुषस्य उपरि वाक्निर्माणं भविष्यति कस्मिन् कस्मिन् विषये वदनं कः एषः सः भवान् बालकः यः सः उपरि वाक्निर्माणं सर्वप्रथमं पिंटू कुमारः वाक्निर्माणं करिष्यति।
का सम्यक रूपेण संस्कृत भाषां वदनं करोति। एषः चंद्रकांतः अस्ति, भवान् मुख्य प्रशिक्षकः अस्ति, सः कंदुकेन क्रीडति, सा बालिका विद्यालयं गच्छति। कः बालकः? कः बालकः गायति, गीतं गायति? यः सः? यः लघु बालकः अस्ति, सः मम भ्राता अस्ति। सुन्दरं। भवान् आह्वानं करोतु, केवलं पुरुषस्य उपरि वाक्निर्माणं सर्वेषां कृते एकम् एकम् आह्वानं करणीयम्। अस्तु, प्रथमे अहम् उपासनार्य आह्वानं करोमि, पुरुषस्य कृते वाक्यं निर्माणं करोतु। एषा महोदय सम्यक रूपेण संस्कृत वदनस्य कृते प्रयासं करोति। कः बालकः क्रीडति? यः बालकः संस्कृत गीतं गायति, सः छात्रः अस्ति। भवान् सम्यक रूपेण गीतं गायति? अभवत्। सुन्दरं, सुन्दरम्। इतानन्तरं मोहम्मद् अनस्, मोहम्मद् अनस् महोदय पुरुषस्य कृते। अहम् अत्र कुत्र तत्र वाक्यं कर्तुं शक्नोति? आम्, सा दिल्ली पठति, तत्र एव निवसति, तत्र भवान् पिण्टु अस्ति, भवति ते बालकः कुत्र गच्छति, भवान् कुत्र निवसति, कुतः चलिष्यति, सा दूरी कृते का बालकः पठति, भवान् किं करोति, भवान् हृदयं संस्कृतं वदन्ति। अभवत्। सुन्दरं, सुन्दरं महोदय, धन्यवादः, धन्यवादः। इदानीन्तरं चन्द्रकान्त मिश्र महोदय। आं महोदय। एषा बालकः सम्यक् रूपेण संस्कृतं वदति। सः बालकः संस्कृतं वदनस्य कृते प्रयासं करोति। यः बालकः सम्यक् रूपेण संस्कृतं वदति, सः मम भ्राता अस्ति। भवान् सम्यक् रूपेण संस्कृतं वदति। कः बालकः क्रीडाक्षेत्रे क्रीडति? सम्यक्, धन्यवादः महोदय, धन्यवादः। इतः अनन्तरं नीलं खासा महोदय। नमो नमः महोदय। पुरुषस्य कृते वाक्यं निर्माणं करोतु, यथा कः वदतु। सा बालका कन्दुकं खेलन्ति। सः बालका खेलति, खेलति। सः बालका फलं रोचते, खादति, खादति। सरल वाक्यं वदतु। एषः, सः, कः, भवान्, बालकः, उपरि वाक्निर्माण। सः बालिका क्रीडति। बालकः, बालकः पुरुषस्य कृते। आम् महोदय। सः बालकः आम्रं खादति। आम्रं खादति। ऐसा बालका मम पार्श्वे तिष्ठति। सुंदर। अहं किम् उपरि वदामि? अभवत्, अभवत्, भवती उत्तमं। धन्यवादः, धन्यवादः। एषा, सः, कः, भवान्, बालकः,
यह सह उपरी वाक्य निर्माण भवान कुत्र गच्छति अत्र अत्र मम पार्श्वे पुस्तकम् अस्ति सुन्दरम् अति सुन्दरम् अन्यस्य कृते इदानीं नितो विद्यालयतः गृहं गच्छति धन्यवादः भवती सुन्दरम् उक्तवती धन्यवादः महोदय इदानीं नितो महोदय स्वागतं महोदय सर्वे नमो नमः क बालक गच्छति भवान कुत्र पठति अत्र मम मातु अस्ति यत्र मम विद्यालये भवति सः बालका पठति सः बालिका खादति सः भोजनं पचति पुरुषस्य कृते वाक्यनिर्माणं करणीयं सर्वे श्रुण्वन्तु कस्मिन् कस्मिन् विषये वदनं कः एषः सः भवान् बालकः यः सः उपरि वाक्यनिर्माणं सुन्दरं वदति भवती सुन्दरम् अति सुन्दरं धन्यवादः अन्य अनामिका कुमारी महोदय भवान् कुतः आगत्य अस्य शिबिरे संस्कृतं वदनं बदनस्य कृते इच्छामि इच्छति सः बालकः मम मित्रम् अस्ति एषा बालकः क्रीडा क्षेत्रे क्रीडति कः बालकः अत्र आगत्य गच्छति सुन्दरं वदतु यः बालकः गच्छति सः मम भ्राता अस्ति सुन्दरं सुन्दरम् अति सुन्दरम् इदानीन्द्र उग्रनारायण झा महोदय धन्यवादः स्वागतं महोदय नमो नमः एषः बालकः अत्र खेलति सः बालकः सम्भाषणशिबिरे संस्कृतं पठति कः महोदयः अत्र आगत्य शिक्षादानं करोति यः बालकः क्षेत्रः क्रीडति स मम पुत्रः अस्ति अतिसुन्दरम् अतिसुन्दरं भवान् अतिसुन्दरम् उक्तवान् वाक्यनिर्माणं सम्यक् कृतवान् इतानन्तरं धन्यवादः महोदय इतानन्तरं प्रदीप् कुशवाहा महोदय प्रदीप् कुशवाहा महोदय शीघ्रम् आगच्छतु हलो दृष्टि पटले वीडियो आन् करोतु उद्घाटनं करोतु दृष्टि पटले वाक्यं कस्मिन् वाक्यनिर्माणे एषः सः कः भवान् बालकः एषः बालकः अस्ति भवान् कुत्र गच्छति अनन्तरं वदतु पुरुषस्य उपरि एषः सः कः भवान् बालकः न यः सः त्वं कः नाम अस्ति त्वं न त्वं प्रयोग न भवान् भवान् कः अस्ति भवान् भवान् बालकः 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 कुत्र गच्छति हा सुन्दरम् अति सुन्दरं त
प्रदीप न कुशवाहा सम्यक वदति सुंदरम इतानंतरम इतानंतरम सुमन शर्मा महोदय अत्र दृष्टिपटले कै दर्शयति अस्य दृष्टिपटले मम गुरुः दर्शयति अत्र अत्र प्रकोष्ठेः कै तिष्ठति अत्र प्रकोष्ठेः मम भ्राता तिष्ठति तत्र सः कदलीफलं खादति अत्र है का सन्ति कः पुरुषाः सन्ति अत्र त्रयः पुरुषाः भ्राताः भ्राताः भ्रातज अग्रज अनुजाः मम सदस्यगणाः तिष्ठन्ति एन खादति च पुनः सुनोतु कः एषः सः भवान् बालकः यः सः उपरि वाक्यवदनम् अत्र कः सः बालकः गच्छन्ति सा बालका खादति सः बालकः विद्यालयं पठति सः शिक्षाः सः गुरुदेव आशीर्वाद प्राप्नोति सा बालकः खादति ही सः बालकः आम्रं खादति तस्य सः बालिका बालकः च क्रीडाक्षेत्रे क्रीडति सुन्दरं सुन्दरं अति सुन्दरं यः पठति सः बालकः अस्ति भवान् कः अस्ति न बालकः गृहं गच्छति भवती तु सुन्दरं वदति अति सम्यक् अहम् अति प्रसन्नः सुन्दरम् इतानन्तरं धन्यवादः महोदय इतानन्तरं संगीता प्रजापति सः बालकः कन्दुकेन क्रीडन्ति सः बालकः कन्दुकेन क्रीड सः बालकः कन्दुकेन क्रीडति एषः बालकः महेश अस्ति सः मन्दिरम् ईश्वर महेशः अस्ति भवान् कुत्र गच्छति या लिखति सा मम भ्राता अस्ति यः लिखति यः लिखति सा मम भ्राता अस्ति सम्यक् सम्यक् अति सुन्दरं सुन्दरम् इतानन्तरं रामनाथ पाण्डे महोदय अहं महोदय नमो नमः महोदय पुरुषस्य कृते वाक्यनिर्माणं सः विद्यालयं गत्वा पठति एषः बालकः क्षेत्रे क्रीडति कः महोदय श्यामं पाठयति भवान् कुत्र अन्विषति बालकः फलं खादति या पठति स मम शिष्य अस्ति सुन्दरं सुन्दरं धन्यवादः महोदय इतानन्तरं कृष्णकान्त मिश्र महोदय अनिल चौबे का पिंटू महोदय अनिल चौबे पार्श्वे लिंक प्रश्नं करोतु अस्तु महोदय आम महोदय सः बालकः मन्दं मन्दं धावति एषः बालकः संस्कृतं पठति यः बालकः उच्चैः संस्कृतं वदति सः मम मित्रम् अस्ति भवान् कुत्र गच्छति कोऽपि शेषः अस्ति सुन्दरम् अतिसुन्दरं भवान् सम्यक् उक्तवान् अति सुन्दरम् इतानन्तरं अर्जुन सिंह महोदय यह बालकः गच्छति महोदय दृष्टिपटले आगच्छतु कृपया महोदय मम दृष्टिपटले समस्या अस्ति वा समस्यामस्ति परन्तु सम्यक् करणीयम् प्रतिदिनं दृष्टिपटले आगमनम् अति आवश्यकमस्ति शिबिरे
अद्य नागच्छति किमपि चिन्ता न परन्तु प्रतिदिनं नागमिष्यति इति न भवति सुन्दरं वदतु एषः बालकः अत्र क्रीडति सः बालकः कन्दुकेन क्रीडति भवान् कुत्र गच्छति भवान् के अस्ति बालकः कुत्र गच्छति सुन्दरं सुन्दरं अति सुन्दर इदानीं प्रेमलता कस्य महोदय प्रेमलता अस्तु महोदय भवान् कुत्र गच्छति भवान् मन्दिरं गच्छति एषः बालकः आपणं गच्छति एषः बालकः विद्यालयं गच्छति सः मम भ्राता अस्ति यः खादति सः मोहन अस्ति यः पूजति सः भक्ता अस्ति कः संस्कृतं न वदति सः संस्कृतं वदति बालकः पठति बालकः आगच्छति धन्यवादः प्रेमलता सुन्दरं वदति सम्यक् इदानीं राहुल पासवान महोदय नमो नमः महोदय नमो नमः नमो नमः वदतु सा बालका सत्यं वदति भवान् किं करोषि अत्र अहं पाठं पठामि भवान् किं करोति भवान् किं करोति अत्र अहम् एकं पाठं पठामि तत्र बालिका क्रीडन्ति क्रीडते क्रीडते तत्र बालकः क्रीडति धन्यवादः सुन्दरं सुन्दरम् अति सुन्दरं राहुल पासवान् अपि सुन्दरं वदति इदानीं विजेन्द्र सिंह महोदय ऐसा कह भवान उपरी वाक निर्माणं करोतु ऐसा बालका अस्ति भवान कुत्र गच्छति ता मंदिरम अस्ति सा बालका फलं खादति यः गीतं गायति सा मम मित्रं सुन्दरम् अति सुन्दरं विजेन्द्रमहोदय अपि सुन्दरं वदति धन्यवादः महोदय सरोज शुक्ला महोदय सरोज शुक्ला आगच्छति ध्वनि ऐसा बालका अस्ति यः बालका मोदकं खादति कन्दुके क्रीडति अहं भ्राता अस्ति बालकः विद्यालयात् गृहं गच्छति सुन्दरं सुन्दरं न अद्य भवती उत्तरं कोऽपि शेषः सम्प्रति सुजाता घोषा शेषः अस्ति महोदय रुमाचारी प्रमोद उपाध्याय नास्ति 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 श्रद्धा कुमारी पूर्वे आसीत् अद्य नास्ति अच्छा सुन्दरं सुजाता घोष आं महोदय नमो नमः नमो नमः भवती आगच्छति तर्हि सुन्दरं लगति आगच्छतु दृष्टिपटले आगच्छतु
अस्तु महोदय आगन्तुं चेष्टां करोमि। चेष्टां कथं करोति आगच्छतु शीघ्रं। महोदय अहम् एषः बालकः अस्ति। सः बालकः पुस्तकं पठति। कः बालकः विद्यालयं गच्छति। भवान् किं करोति? परन्तु सः बालकः सुन्दरं भोजनं पचति। एकं वाक्यं भवती उपरि अहं वदामि, भवती दृष्टिपटले न आगच्छति। महोदय स्वल्पं समस्यामस्ति। समस्या अस्ति, सुन्दरम्। इदानीन्तरं सम्प्रति अभवत् अस्माकं मध्ये परम आदरणीय डाक्टर् अनिल् कुमार् चौबे महोदय आगतवान्। महोदय भवतः स्वागतम् अस्ति। अनिल् चौबे महोदय आगत्य वदतु। इदानीन्तरं शैलेन्द्र सिन्हा अपि अस्ति न? सम्प्रति तु नास्ति। अच्छा, कोऽपि चिन्ता न। अस्ति शैलेन्द्र सिन्हा अस्ति, अहं जानामि। परन्तु अनिल् चौबे महोदय पूर्वं गीतं प्रस्तुति करिष्यति। कारणं गीतं भवति तर्हि मनः लगति, तत्पश्चात् शैलेन्द्र सिन्हा महोदय अपि स्वविचारं प्रकटीकरिष्यति। अनिल् चौबे महोदय, नमामि सर्वेषां कृते, नमस्कार। नमामि महोदय, नमामि। सुन्दरं, भवान् आगच्छति, शैलेन्द्र सिन्हा अस्ति, पूर्वम् अनिल् सिंह पूर्वमेव विचारं प्रकटीकृत्वा आगतवान् न, मिथिलेश झा अपि। अतः भवान् गीतम् एकं सुन्दरं प्रस्तुति करोतु अनिल् चन्द महोदय। गायामि गायामि। आगच्छन्तु शिविरे, आगच्छन्तु शिविरे, संस्कृतं वदन्तु हो। आगच्छतु शिविरे, संस्कृतं वदन्तु हो। आगच्छतु शिविरे, संस्कृतं वदन्तु हो। ध्वनि गच्छति नु, ध्वनि अस्ति वा न? आमोदय आमोदय। सुन्दरं सुन्दरं महोदय। आगच्छतु शिविरे, संस्कृतं वदन्तु हो। आगच्छतु शिविरे, आगच्छतु शिविरे, संस्कृतं वदन्तु हो। आगच्छतु शिविरे, संस्कृतं वदन्तु हो। आगच्छतु शिविरे, संस्कृतं वदन्तु हो। आगच्छ आगच्छ भ्राता भगिन्यो, आगच्छ आगच्छ भ्राता भगिन्यो, सर्वे मिलित्वा संस्कृतं वदन्तु। आगच्छ शिविरे, संस्कृतं वदन्तु। आगच्छ शिविरे, संस्कृतं वदन्तु। ल जाम्बेते त्यक्तुं शिविरे, ल जाम्बेते त्यक्तुं शिविरे, ल जाम्बेते त्यक्तुं शिविरे हो।
गच्छसि वीरे संस्कृतं वदन्तो हो आगच्छसि वीरे संस्कृतं वदन्तो हो शोधम अशोधम वदन्तु शिविरे शोधम अशोधम वदन्तु शिविरे शुद्धम कृत्वा शुद्धम कृत्वा संस्कृतं वदन्तु आगच्छसि वीरे संस्कृतं वदन्तु आगच्छसि वीरे संस्कृतं वदन्तु आगच्छसि वीरे संस्कृतं वदन्तु जयतु भारतं जयतु संस्कृतं नमस्कार अति सुंदरम भवान आगच्छति गीतम हृदय न गायति संस्कृत गीत द्वारेण प्रेरणा ददाति शिविर सदस्य अति प्रसन्न सन्ति लिंक तो प्रतिदिन अस्ति लिंक परिवर्तनम न भवति सर्वेषां कृते सूचना एक लिंक द्वारेण प्रतिदिनम योजनीयम लिंक परिवर्तनम न दस दिवसात्मक मध्ये केवलम एकम लिंकम अस्ति अनिल चौबे महोदय न जानाति अत अहम कथयामि शैलेंद्र सिन्हा अद्य अहम न प्रेषितवान अत भवान चिंतन करोति लिंकम न आगतवान पिंटू महोदय से विशेषता एकम लिंकम निर्माणम कृतवान प्रतिदिन से कृते है न इति तु अहम अति प्रसन्न शैलेंद्र सिन्हा महोदय आगत्य न गीतम वा स्वविचारम यत भवान इच्छति तत् प्रस्तुति करोतु कारणम इति न प्रस्तुति नमो नमः सर्वेषां कृते नमो नमः अद्य अहम अत्र उपविश्य श्रृणोमि अस्माकं जे संस्कृत प्रशिक्षुणः सन्ति केन प्रकारेण ते वदन्ति अतः मनसि प्रसन्नता अपि भवति यत् शनैः शनैः ये संस्कृतानुरागिणः सन्ति ते वक्तुं प्रयासं कुर्वन्ति यदि एतेन प्रकारेण प्रतिदिनम् अभ्यासं करिष्यन्ति तर्हि तु सम्यक् ते वदिष्यन्ति इति आशां करोमि अहम् कारणमस्ति यत् अस्माकं संस्कृतभाषायाम् अनेकाः सूक्तयः सन्ति तेषु सूक्तिषु उक्तमस्ति यत् अनभ्यासे विषम विद्या परहस्तं गतं धनं कार्यकाले समुद्रबिन्ने न सविद्या न धनं यदि वयम् अभ्यासं करिष्यामः मुहुर्मुहुः अभ्यासं करिष्यामः वारं वारम् अभ्यासं करिष्यामः तर्हि वयं वदिष्यामः एव अत्र विवादः नास्ति परन्तु भवन्तः प्रतिदिनं शिविरे आगच्छन्तु प्रतिदिन समये समयस्य उपविश्य शृणोतु श्रुत्वा शनैः शनैः वदिष्यन्ति तर्हि सम्यक् रूपेण वदिष्यन्ति इति आशां करोमि अस्तु अस्माकं सम्मुखे अस्माकम् अनिल चौबे महाभागः अस्माकम् अग्रजः अस्ति तस्य गीतम् इदानीं गातुम् इच्छामि तस्य एकं गीतम् अस्ति संस्कृतं विना अयि भो संस्कृतं विना जीवनं तु व्यर्थम् अस्ति संस्कृतं विना पूर्वस्मिन् शिवे अति सुन्दरं पूर्वस्मिन् शिवे गायतु
आज्ञा भवेत् तर्हि साधु संस्कृतं विनायै भो संस्कृतं विनायै भो संस्कृतं विना जीवनं तु व्यर्थमस्ति संस्कृतं विना जीवनं तु व्यर्थमस्ति संस्कृतं विना एषा सरलतमा भाषा अस्ति भारत मातुः आसास्ति अतीव सुबोधारे रे अतीव सुबोधारे रे नहीं कठिना जीवनं तु व्यर्थमस्ति संस्कृतं विना जीवनं तु व्यर्थमस्ति संस्कृतं विना मनसा संस्कृत मातुः सेवा वचसा संस्कृत मातुः सेवा संस्कृतं प्रचार है भो संस्कृतं प्रचार है भो इह कर्मण जीवनं तु व्यर्थमस्ति संस्कृतं विना जीवनं तु व्यर्थमस्ति संस्कृतं विना धन्यवाद जयतु संस्कृतं जयतु भारतम् अति सुन्दरं बहु सुन्दरं सरेन्द्र स्मरणम् आसीत् प्रस्तुति कृतवान् आगच्छति इति इति तु सौभाग्यः शिविरस्य सदस्याः अधिकाधिक लाभः प्राप्तं कुर्वन्ति कारणं अनिल सिंह महोदयः मिथिलेश झा महोदयः अनिल चौबे महोदयः शैलेन्द्र सिन्हा महोदयः सम्प्रति अस्ति महेश मिश्र महोदयः तर्हि आह्वानं करोतु सः अपि किञ्चित् वदतु कारणं सः अपि हृदयेन सहयोगं करोति समाचारपत्रे आगच्छति तर्हि महेश महोदयस्य एव परिणामः सः सर्वदा प्रचारस्य कृते संस्कृतभाषा उत्थानं कथं भवेत् एतस्य कृते सर्वदा चिन्तनं करोति अत एव महेश मिश्र महोदयः अपि वाक्यं श्रवणं न आवश्यकम् अस्ति वरिष्ठ प्रचारकः साहित्यकारः और एषः पत्रकारः अस्ति वरिष्ठ पत्रकारः अस्ति साहित्यकारः अस्ति हिंदी भाषायां एषः महोदय अधिकं सहयोगं कृतवान् अस्ति उत्तर प्रदेशे तु आधारस्तम्भ अस्ति हिंदी भाषायाः कृते सर्वदा हिंदी भाषायाः कृते संस्कृत भाषायाः कृते चिन्तनं करोति महेश मिश्र महोदय अहं हृदयेन स्वागतं करोमि आवाज पहुंच रही आ रही आवाज आ रही है सर्वे आगच्छति आगच्छति अभी अभी हम माधुरी मिथिलेश झा को सुन रहे थे तो वो कह रहे थे कि संस्कृत में इतना बोलो कि कम से कम पागल हो जाओ तो मुझे एक पंक्ति याद आ गई संस्कृत में बोलो तो ऐसे बोलो कम से कम पागल हो जाना तो वास्तव में किसी भाषा के प्रति किसी देश के प्रति जब पागल की स्थिति में व्यक्ति पहुंच जाता है तो अपने को त्याग और बलिदान की मुद्रा में पाता है और यही संस्कृत के प्रति होना चाहिए ऐसा झा जी ने कहा और बीच में भी गीत सुना तो निश्चित है कि जैसे ओझा जी बता रहे थे डॉक्टर मुकेश जी कि अनिल डॉक्टर अनिल चौबे का गीत सुनकर गीत में रमणीयता होती है उसमें लचीलापन होता है संगीत होता है तो स्वाभाविक आकर्षण बढ़ जाता है किसी भाषा में हो और संस्कृत के भाषा में तो जो गीत प्रस्तुत करे जाते हैं आप पढ़े दोनों गीत जो आदरणीय मुकेश जी ने भेजे और चौबे जी का सुना तो निश्चित है कि रुचि पैदा हुई है और कोशिश यही रहेगी कोई कोई गीत हम जो याद करें और परिवार के लोग भी याद करें और निश्चित बार बार हम यही आश्वासन दे सकते हैं कि छोटे छोटे आज हम सोच रहे हैं कि जब तक शिविर का समापन होगा उसके पूर्व में ही
दो एक दिन में हम छोटे छोटे वाक्यों को संस्कृत में अवश्य बोलने का पटल पर प्रयास करेंगे, यही मेरा संकल्प है। जैसा कि पिंटू जी ने संकल्प लिया कि हम निरंतर चलाते रहेंगे। बड़ा अच्छा लगा मुकेश जी, रागिनी जी और जो ज्ञान झा और इत्यादि लोग हैं उनसे कि नई पीढ़ी में पिंटू जी आ रहे हैं, और इससे प्रेरणा लेकर वो एक पंक्ति, एक झील में पत्थर उछाला जाए फिर हलचल न हो, झील में पत्थर उछाला जाए फिर हलचल न हो, ये तभी संभव है उसमें बूंद भर हुई जल न हो। यदि कहीं चेतना बची है, प्रेरणा बची है, तो उससे निश्चित होगा नई पीढ़ी की जो कृष्णकांत हैं और अभी रामनाथ जी हैं, अभी वो उपासना थी, ऐसे लोग भी ऐसे शिविरों से प्रेरणा लेंगे, आने वाले समय में यही कर्णधार बनेंगे, और हम भी पूरा प्रयास करेंगे कि पटल पर कुछ न कुछ संस्कृत इसी शिविर में बोलने का प्रयास करेंगे। धन्यवाद, धन्यवाद। सुंदरम हृदय न स्वागतम पिंटू महोदय, समय तो अभवत अत कल्याण मंत्र द्वारा समाप्त कर प्रतिदिन शिविरे अत सर्वे सदस्य शिविर सदस्य तो अधिकम गीतम गातुम इच्छन्ति, विचारम प्रकटीकर्तुम इच्छन्ति, परंतु सर्वेषां कृते तो समय निर्धारित अस्ति, अतएव शनै शनै भविष्यति, समय मिलिष्यति। अद्य अपि सर्वे शिविर सदस्य उक्तवन्तः इति गर्वस्य विषयः, अहं तु अधिकम् इच्छामि संस्कृत सदस्याः, मम इव मम मित्राणि इव संस्कृतं वदन्तु तर्हि तु सुन्दरम्। आ महेश मिश्र महोदय अपि लघु लघु वाक्यं यदि शिविरे भवति तर्हि अहं प्रश्नं करिष्यामि, इतः अनन्तरं तर्हि वाक्यनिर्माणं करिष्यति। कथितमस्ति शनैः कन्या शनैः पन्था शनैः पर्वतलङ्घनं शनैः विद्या शनैः वित्तं पञ्चेतानि भवति शनैः शनैः कृते प्रयत्ने किं न लभेत, यदि हृदय न प्रयास भवेत् तर्हि तु अत्र मित्राणि अनुजः सर्वे मिलित्वा तत् कार्यं कुर्वन्ति तर्हि चिन्ता कथम्। रागिनी वर्मा महोदया न अपि प्रतिदिनम् आगत्य स्वविचारं प्रकटी करोति, अहम् अपि आभारी, मम अग्रजा रागिनी वर्मा महोदया सुन्दररूपेण स्वविचारं प्रकटी करोति। पिंटू महोदय समाप्तं न कल्याण मंत्र द्वारेण। अत् कल्याण मंत्र ॐ सर्वे भवन्तु सुखिना, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। सर्वेषां कृते नमो नमः। सर्वेषां कृते नमो नमः। शैलेंद्र सिन्हा सर्वेषां कृते नमस्कार, शिवरात्रौ, नमो नमः, शिवरात्रौ, सुंदर शिवरात्रौ, शिवरात्रौ, समय मिलिष्यति न आद्य सर्व शुक्ला अपि सुंदरम् उक्तवती उत्तर प्रदेश राहुल पासवान अपि उत्तमवान् न सर्वे सुंदर।